देवकी कृतं श्रीकृष्णजन्मस्तुतिः। देवक्युवाच रूपं यत्तत्प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्वं साक्षाद्विष्णुरध्यात्मदीपः। नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः। योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम्। निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये। मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत्। त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः सेते मृत्युरस्मादपैति। स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि। रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां प्रचेष्टाः। जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः। उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम्। विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्। बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत्। रूपं यत्तत्प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्वं साक्षाद्विष्णुरध्यात्मदीपः। नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः। योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम्। निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये। मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत्। त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थः सेते मृत्युरस्मादपैति। स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि। रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां प्रचेष्टाः। जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः। उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम्। विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्।
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां ग्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्
बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारम् सत्तामात्रं निर्विशेषं निरीहं स त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयां स्तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृक्षयाद्य स्वस्थः सेते मृत्युरस्मादपैति स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां प्रसिष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवेद्धेतोः कंसादहमधीरधीः उपसंहर विश्वात्मन् नदोरूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भू दहो नृलोकस्य विडम्बनं हि तत् दहो नृलोकस्य विडम्बनं हि तत् श्रीमद्भागवते दशमस्कन्धे तृतीयध्यानान्तर्गता देवकी कृता स्तुतिः सम्पूर्णम्।